ओम मुनित्रयं नमस्कृत्य दुःखैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणं पठन्तः स्मः। तत्र प्रकरणस्यास्य अस्माकं क्रमे प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे तत्र सर्वादौ वयं सूत्रं पठितवन्तः इवे प्रतिकृतौ इति। तस्य तत्र अर्थः दृष्टः यत् उपमानत्वार्थे वर्तमानात् प्रातिपदिकात् कन् स्यात् प्रतिकृतिभूते उपमेये विवक्षिते इति तत्र अर्थः दृष्टः। तत्र प्रतिकृतिः इत्यस्य अर्थः विज्ञातः। मृदादिनिर्मिता प्रतिमा प्रतिकृतिः भवति इति। अतः तत्र अश्वः इव प्रतिकृतिः अश्वकः इति उदाहरणं तत्र साधितं। प्रत्युदाहरणमपि तत्र दृष्टं। प्रतिकृतौ किं गौरिव अश्वः गौरिव गवयः इति। तदनन्तरं संज्ञायाञ्च इति सूत्रम् अग्रे अस्माभिः पठितम्। इवार्थे कन् स्यात् समुदायश्चेत् संज्ञा इति तस्य अर्थः दृष्टः। तत्र सूत्रारम्भस्य प्रयोजनमपि मूले एव उक्तं। तच्च ज्ञातम् अप्रतिकृत्यर्थम् अयम् आरम्भः इति। ततः अश्वसदृशस्य संज्ञा अश्वकः उष्ट्रकः इति रूपद्वयं च तत्र साधितं। तदनन्तरं लुम् मनुष्ये इति तत्र अस्माभिः सूत्रं पठितं। तस्य अर्थः दृष्टः। संज्ञायाञ्च इति विहितस्य कनः लुप् स्यात् मनुष्ये वाच्ये इति अर्थः तत्र दृष्टः। ततः चञ्चा तृणमयः पुमान् नाम उदाहरणं तत्र व्याख्यातं प्रदत्तं। तत्र चञ्चा इति शब्दस्य अर्थः आदौ उक्तः। चञ्चा इव मनुष्यः अपि चञ्चा एव भवति, वध्रिका इव मनुष्यः अपि वध्रिका एव भवति इति। तत्र यः कन् तस्य कनः नाम संज्ञायाञ्च इत्यनेन विहितः यः कन् तस्य कनः अत्र अस्माभिः लुप् दृष्टः। ततः तत्र सूत्रं पठितं जीविकार्थे चापण्ये इति। तस्य अर्थः दृष्टः। जीविकार्थं यत् अविक्रियमाणं तस्मिन् वाच्ये यः कन् भवति तस्य लुप् भवति इति। तर्हि तत्र उदाहरणं दृष्टं। वासुदेवः नाम वासुदेवतुल्या जीविकार्थः अविक्रेया प्रतिकृतिः इति। एवमेव शिवः इति। शिवतुल्या जीविकार्थः अविक्रेया प्रतिकृतिः इति च तस्य उदाहरणम् अस्माभिः दृष्टम्। स्कन्दः इत्यपि उदाहरणं साधितं। तत्र उक्तं देवलकानां जीविकार्थासु देवप्रतिकृतिषु इदं नाम तत्र महापुरुषाणां विग्रहान् उत्थाप्य मूर्तीन् उत्थाप्य लोके भ्रमन्ति अटन्ति। पश्यन्तु अयं विग्रहः वर्तते, एषः अस्माकं महापुरुषः आसीत्, देवतुल्यः महापुरुषः आसीत्, एषः अनुसरणीयः इति मूर्तिम् उत्थाप्य सर्वत्र ये अटन्ति ते तादृशानां जनानां देवस्य प्रतिकृतिषु इदम् उच्यते नाम इदं लुब्विधानम् उच्यते इत्यर्थः। ततः तत्र प्रत्युदाहरणं दृष्टम्। अपण्ये किं हस्तिपकान् विक्रीणीते।
नाम तत्र यदि तु पण्यत्वं भवति नाम विक्रयणत्वं तत्र यदि विवक्षितं भवति तर्हि तु कन् भवत्येव। अतः कनि सति हस्तिपकान् इति रूपं तत्र सिद्धं भवत्येव। तदनन्तरं देवपदादिभ्यश्च इति सूत्रम् अस्माभिः तत्र पठितं। सूत्रस्य अर्थः दृष्टः। तत्र इवे प्रतिकृतौ इति विहितस्य देवपदादिभ्यः परस्य कनः लुप् स्यात् इति सूत्रस्य अर्थः अस्माभिः दृष्टः। ततः तत्र उदाहरणं दृष्टं। देवपथः, देवानां पन्थाः देवपथः, एवमेव हंसानां पन्थाः हंसपथः। अत्रापि कन् विहितः, तदेव प्रतिकृत्यर्थकः कन् विहितः, नाम इवे प्रतिकृतौ इत्यस्मिन् अर्थे तस्य प्रकृते लोपः अथवा लुप् अस्माभिः दृष्टः। देवपथादिगणः आकृतिगणः भवति, तस्मात् एवं जातीयाः अन्येपि प्रयोगाः अत्र शक्याः अन्तर्भावयितुम्। ततः तत्र अग्रे अस्माभिः सूत्रम् इदानीं पठनीयमस्ति, परन्तु देवपदादिभ्यश्च इति सूत्रगतः विचारः व्याख्यायां किञ्चित् यः क्रियमाणः वर्तते तद् किञ्चित् अस्माभिः कर्तव्यः वर्तते। तत्र तस्य विचारस्य काचित् स्पष्टता अस्माभिः प्राप्तव्या वर्तते। तत्र गतपाठस्य अन्ते व्याख्यायाम् अस्माभिः एका कारिका पठिता। काशिकायां या कारिका उद्धृता वर्तते, अर्चासु पूजनार्थासु चित्रकर्मध्वजेषु च इवे प्रतिकृतौ लोपः कनो देवपथादिषु इति तत्र काशिकायां पठितं यत् तत्र श्लोकोदाहरणम् अथवा श्लोकमाध्यमेन उदाहरणं तु नास्ति इदं, परन्तु श्लोकमाध्यमेन कनः लुब् विधानं यद् काशिकायां श्लोकत्वेन पठितं वर्तते तस्य अग्रे व्याख्याता इदानीं चर्चां कुर्वन् अस्ति। तस्य श्लोकस्य व्याख्यानपूर्वकम् अस्माकं कृते अर्थं कथयन् अस्ति। एतावान् भागः अस्माभिः गतपाठे पठितः। अयं च तत्र तद्धितेषु स्वार्थिकप्रकरणस्य प्रथमः पाठः अस्माकं क्रमे तत्र सम्पन्नः। अधुना तावत् अस्य तद्धितेषु स्वार्थिकप्रकरणस्य अस्माकं क्रमे द्वितीयः पाठः आरब्धः भवति। तत्र अर्चासु पूजनार्थासु इति यत् श्लोकवार्तिकम् उक्तं वर्तते तद्विषये व्याख्याता अग्रे कथयन् अस्ति। किं कथयति? अर्चाः प्रतिमाः पूजार्थासु तासु चित्रकर्मसु ध्वजेषु देवपथादिगणपठितेषु एते अत्र केचन परिगणिताः वर्तन्ते विषयाः। अर्चाः इत्यस्य तु प्रतिमाः इत्येव अर्थं कुर्वन् अस्ति एषः। यद्यपि अर्चाः इत्यस्य अन्योपि अर्थः भवितुम् अर्हति। अर्चाः अर्थात् पूजाः इत्यपि अर्थः भवितुम् अर्हति। ततः पूजनार्थासु परन्तु पूजनार्थः पृथक्तया गृहीतः, अतः अर्चा इत्यस्य द्विरुक्तिः न भवेत् इति कृत्वा भिन्नार्थः स्वीकृतः स्यात् इति चिन्तयामि। अथवा अनयोः द्वयोः विशेषविशेषणभावः अत्र अवगन्तव्यः। तत्रैव च युक्तिः वर्तते। अर्चासु पूजनार्थासु, पूजनार्थासु अर्चासु चित्रकर्मध्वजेषु च
अपि च चित्रकर्माणि यानि वर्तन्ते, एवं खलु, ध्वजाः ये वर्तन्ते, एवं खलु, कथयति गणपठितेषु देवपथादिगणपठिताः सन्ति ये शब्दाः, तेषु इवे प्रतिकृतौ इति विहितस्य कनः लुब् इत्यर्थः। तत्र क्रमशः सर्वस्यापि विषयस्य एकमेकम् उदाहरणमपि अग्रे वदिष्यति। इवे प्रतिकृतौ इत्यनेन विधीयते यः कन् तस्य कनः लोपः भवति इति। अग्रे कथयति तद्राजस्य बहुश्रुतेनैवास्त्रियाम् इति सूत्रे कैयटोप्येतं श्लोकं पपाठ इति। नाम तद्राजस्य बहुश्रुतेनैवास्त्रियाम् इत्यस्मिन् सूत्रे कैयटाचार्यः अपि एतस्य श्लोकस्य पाठं करोति इति। एवं खलु। ततः कथयति, नाम एकैकस्य उदाहरणं ददाति। अर्चासु यथा शिवः विष्णुर्गणपतिरित्यादि, इमानि उदाहरणानि अस्माभिः दृष्टानि एव। एवं खलु, नाम जीविकार्थे चापण्ये एतस्यैव प्रपञ्चनम् अस्मिन् श्लोके वर्तते इति भावः। केचन विषयाः अन्येपि उक्ताः वर्तन्ते। सम्यक्। ततः चित्रकर्मार्थः प्रायः एतावता न दृष्टः अस्माभिः। अस्तु, नाम सूत्रमाध्यमेन पश्यामः। चित्रकर्मसु यथा रावणः, कुम्भकर्णः, इन्द्रजित् इत्यादि, एवं किल। तर्हि चित्रकर्माणि अत्र कर्मणाम् अथवा नाम चित्रत्वसम्बन्धीनि यानि कर्माणि सन्ति तस्यापि अत्र अर्थविवेचनम् अस्माभिः द्रष्टुं शक्यते। एकं तु नाम रावणकुम्भकर्ण इन्द्रजिदादयः ये आसन् तेषां चित्राणां निर्माणकर्म, एवं खलु। नाम तत् तानि चित्राणि विक्रयणार्थं न, परन्तु क्वचित् स्थापनार्थं। परन्तु एतेषां दुष्टानां चित्राणि को वा निर्माय स्थापयिष्यति। यतः चित्रमपि एकप्रकारकं प्रतिकृतिभूतमेव खलु। अथवा तेषां चित्राणि यानि कर्माणि, चित्राणि नाम विचित्राणि कर्माणि एतेषां राक्षसभूतानां रावणादीनाम् आसन्, तादृशे अर्थे विवक्षिते वा। परन्तु प्रतिकृतेः प्रसङ्गः प्रचलति, अतः चित्रकर्मसु तत्र चित्रभूता प्रतिकृतिरेव अत्र ग्राह्या स्यात् इति अहं चिन्तयामि। स्पष्टतार्थं तु नोक्तम् एतैः। अस्तु, ध्वजेषु इत्यस्य उदाहरणं ददाति। कपिः, गरुडः, वृषभः इत्यादि। ध्वजेषु कपिः दृश्यते अथवा गरुडः दृश्यते अथवा वृषभचिह्नमपि दृश्यते। तत्तत् स्थलविशेषस्य ध्वजस्य चिह्नानि इमानि भवन्ति। एवं खलु। अतः एषु किञ्च तत्र देवपथादिगणः अपि परिगणितः वार्तिके। तर्हि एषु अर्थेषु इमानि उदाहरणानि सम्भवन्ति। अर्चायां, चित्रकर्मणि, देवपथादिगणे पठितः यः शब्दः, ततः प्रतिकृतेः नाम इवे प्रतिकृतौ इत्यनेन यदि कश्चन प्रत्ययः कन् इत्यादिः कृतः वर्तते तर्हि तस्य लुक् भवति, तस्य लोपः भवति। सम्यक् इति श्लोकद्वारा काचिद् व्यवस्था दृश्यते। अत्र यद्यपि एतावता अस्माभिः सूत्रेषु केचन विषयाः न पठिताः, यथा चित्रकर्मणां विषये न पठितम्। देवपथादिगणः पठितः, किञ्च जीविकार्थे चापण्ये इति पठितम्। अथवा जीविकार्थे चापण्ये इत्यत्र एव अर्चापूजादिकं, चित्रकर्मध्वजादिकम् एतेषामपि अन्तर्भावः भवितुम् अर्हति इति कृत्वा तस्य एव सूत्रस्य अयं विस्तारः भवति, श्लोकः एषः इत्यपि वयमत्र चिन्तयितुं शक्नुमः।
समीचीनम् इति अत्र एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयम् अत्रैव अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवं बस्तेर्ढञ् इति। अत्र क्वचित् पाठः वस्तेर्ढञ् इत्यपि अस्ति। वयम् अस्माकं पुरतः यः पाठः दृश्यमानः वर्तते पुस्तके तं पाठमादाय प्रवृत्तिं करिष्यामः। आम्, तत्र सूत्रे पदच्छेदं पश्यामः। द्वे पदे स्तः। वस्तेः इति एकं पदं, पञ्चम्यन्तम् इदं पदं भवति। ढञ् ढञ् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। इवे प्रतिकृतौ इत्यस्मात् सूत्रात् इवे इत्यस्य अनुवृत्तिः भवति। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र लभ्यन्ते। समीचीनम्। व्याख्याता कथयति निवृत्तमिति। मूले तत्र उक्तं खलु निवृत्तमिति नाम इवे इत्यनुवर्तते एव प्रतिकृतौ इति निवृत्तं। नाम इवे इत्यस्य अनुवर्तनमेव अधुना वर्तते। प्रतिकृतौ इति तु यत् पदं वर्तते तस्य तु निवृत्तिः जाता इति कथयति अग्रे। अस्वरितत्वात् इति भावः। नाम स्वरितत्वं नास्ति इति कृत्वा, यतः स्वरितेन वयम् अनुवर्तनम् अथवा गतपदस्य अधिकारम् अग्रिमसूत्रेषु वा अग्रिमसूत्रे वा अवगच्छामः इति स्वरितेन अधिकारः इत्यत्र पठितं खलु। अतः कथयति आम्, तर्हि सूत्रार्थः कः? व्याख्यातारं पश्चात् पश्यामः, सूत्रार्थं पश्यामः। अतु वस्तिशब्दः अथवा बस्तिशब्दः यः पाठभेदेन उभयतः विदृश्यते, तस्मात् उपमानार्थे गम्यमाने ढञ् प्रत्ययः भवति। प्रतिकृतिर्नास्ति अत्र। अत्र इवार्थः एव अस्ति। इवार्थे गम्यमाने एव अत्र ढञ् प्रत्ययः भवति इति सूत्रस्य अर्थः भवति। व्याख्याता कथयति संज्ञायाञ्च इत्यादि पूर्वसूत्रेषु क्वापि प्रतिकृतौ इत्यस्य अनिवृत्तेः संज्ञायाम् इत्यादीनि यानि प्राक्तनसूत्राणि सन्ति खलु, तत्र क्वापि प्रतिकृतौ इत्यस्य निवृत्तिः नाभूत्। अनिवृत्तेः न लुब्विधिषु तेषु तदनुवृत्तिरपेक्षिता। लुब्विधिषु तेषु नाम ये केऽपि लुब्विधयः इतः पूर्वं पठिताः, तेषु लुब्विधिषु तदनुवृत्तिरपेक्षिता नाम तस्य अनुवृत्तिः नापेक्षिता इत्युच्यते। एवं खलु। परन्तु कथमिदमुच्यते इति द्रष्टव्यम्। एवं खलु। नाम संज्ञायाम् इति पूर्वसूत्रेषु क्वापि प्रतिकृतौ इत्यस्य अनिवृत्तेः नाम तस्य निवृत्तिः न भवति। अनिवृत्तेः न लुब्विधिषु नाम लुब्विधयः सन्ति। लुब्विधयः कुतः आरब्धाः? लुम्मनुष्ये, जीविकार्थे चापण्ये, देवपथादिभ्यश्च। एवं खलु। एते त्रयः लुब्विधयः वर्तन्ते। सम्यक् कथयति लुब्विधिषु तेषु तदनुवृत्तिरपेक्षिता नाम तस्य अनुवृत्तिः अपेक्षिता इति नास्ति। कस्य? प्रतिकृतेः इत्यस्य। तर्हि संज्ञायाम् इत्यत्र पूर्वमेव उक्तं खलु अप्रतिकृत्यर्थम् अयम् आरम्भः। संज्ञायाम् इत्यत्रैव पश्यन्तु। अतः संज्ञायाम् इत्यत्र एव प्रतिकृत्यर्थः नास्ति, तर्हि ततः उत्तरवर्तिषु सूत्रेषु अपि तस्य अनुवर्तनं नास्ति। एवं खलु। अतः
अत्रापि प्रतिकृतौ इत्यस्य सम्बन्धः अधुना नास्ति। तस्य तु पूर्वमेव निवृत्तिः जाता वर्तते, संज्ञायां च इत्यत्रैव तस्य निवृत्तिः जाता वर्तते, अतः अत्रापि तस्य अनुवर्तनं न भवति इति भावः। समीचीनम् इति उक्त्वा, नाम प्रतिकृतिः इति कुतः न अनुवर्तते, तत्र कारणं नाम सैद्धान्तिकं प्रामाण्यं प्रदाय ततः परम् अधुना तत्र उदाहरति। सूत्रार्थस्तु सरल एव उक्तः अपि। बस्तिरिव वास्तेयं वास्तेयी इति रूपद्वयम् उदाह्रियते। कथयति बस्तिर्नाभिरधोद्वयोः इत्यमरः। बस्तिः इति कस्य नाम भवति इत्यस्ति उच्यमानम् इति चेत् बस्ति इति नाभेः अधः यः भागः भवति, मूत्रेन्द्रियं यावत् वा मलेन्द्रियं यावत् वा यः भागः भवति सः बस्तिः अथवा सा बस्तिः इत्युच्यते। लिङ्गद्वयेपि अस्ति इति कथयन्नस्ति। सम्यक् इति अमरकोशकारः कथयति। तर्हि कथं तत्र विग्रहः कृतः वर्तते? बस्तिरिव वास्तेयम् इति। नाम तदेव इदानीं बस्तिः इव किं किं भवितुमर्हति, तत् वास्तेयम् इति नाम्ना, नाम तस्मिन् अर्थे एव प्रकृते ढञ् प्रत्ययः कृतः वर्तते, अतः तद् वास्तेयम् इति वक्तुं शक्यते। एवं किल इति नपुंसकलिङ्गे नाम विशेष्यानुसारं, विशेष्यं यदि स्त्रीलिङ्गे तर्हि वास्तेयी इत्यपि उदाहरणं तत्र दत्तं वर्तते। अतः वास्तेय इति यदा सिद्ध्यति ततः टिढ्ढाणि टितढ इति उक्तं खलु, तत्र तेन ढयः अपि ग्रहणं भवति। टिढ्ढाणयन्द्वयस्य च इत्यनेन सूत्रेण तत्र ङीपि सति वास्तेयी इति रूपं सिद्धं भवति। अन्यां च प्रक्रियां वयं जानीमः, यत् ढकारस्य एय इति आदेशः, एवं खलु यस्य च इत्यनेन इकारलोपः इत्यादिकं सर्वम् अस्माकं स्फुटमेव इति एतावान् विशेषः अस्मिन् सूत्रे भवति बस्तेर्ढञ् इत्यत्र। अग्रे सूत्रं वर्तते शिलायाढः इति। सम्यक् तत्र सूत्रे द्वे पदे स्तः, शिलायाः इत्येकं, ढः इति च अपरम्। शिलायाः इति पञ्चमी विभक्तेः एकवचनान्तं भवति, शिला इति आकारान्तस्त्रीलिङ्गशब्दस्य। ढः इति तत्र प्रथमाविभक्तेः एकवचनान्तम् इदं रूपं भवति। प्रकृते इवे प्रतिकृतौ इत्यस्मात् इवे इत्यनुवर्तते, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इति एतेषां च अधिकारः अत्र वर्तते। समीचीनं। ततः अग्रे उच्यते, नाम सूत्रार्थः वक्तव्यः। व्याख्याता कथयति इवे इत्येव। मूले तु सामान्यत्वात् अर्थः नोक्तः, अर्थः स्पष्टः एव इति कृत्वा शिलाशब्दः यः वर्तते तस्मात् नाम शिलाशब्दः यदा इवार्थे प्रयुक्तः भवति तादृशात् शब्दात् स्वार्थिकः ढ प्रत्ययः अत्र भवति इति भावः। समीचीनं। तर्हि तत्र उदाह्रियते शिलेव शिलेयम् इति। नाम शिला इव शिला शिलेयम्, यत्र ढ एव अस्ति, ढञ् नास्ति, अतः आदिवृद्धेः प्रसङ्गः नास्ति। ढञ् अयं नास्ति, अयं केवलः ढः इत्येव, अत्र अनुबन्धः नास्ति। एवं किल। अतः शिला एय
यस्य चित्तेन आलोपः शिलेय शिलेय इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रे उच्यते, उदाहरणं तु सिद्धं, परन्तु तत् शिलेयं नाम शिला इव कः भवितुम् अर्हति अथवा किं भवितुम् अर्हति। शिला इव शिलेयं तत्र व्याख्याता कथयन् अस्ति, दध्यादीति शेषः, नाम दधि इत्यादि, दधि वा घृतं वा। तत्र हिमालये यत्र सर्वत्रापि हिमः एव भवति, तत्र घृतं तु सर्वदा अपि पाषाणरूपेण कठोरं भवति पात्रे। यदि अग्नौ अधिशित्य प्रयुञ्ज्महे तदा खादनीयं भवति, अन्यथा तस्य पात्रात् निष्कासनम् एव न भवति, तावत् दृढं भवति। एवमेव क्वचित् दधि अपि तथा जायते, एवं खलु। तदेव हिमालये तु यदि बहिः जलमपि स्थापयामः वयं रात्रौ, तर्हि प्रातःकालं यावत् तज्जलं हिमरूपेण एव लभ्यते। किमुत सामान्यं जलं, तत्रत्याः सरोवराः, नद्यः इत्येवं रीत्या भवन्ति ये, तेऽपि हिमत्वेन तेषां परिवर्तनं जायते, तावत् शैत्यं भवति। तर्हि कठोरः हिमः पाषाणसदृशः एव खलु भवति, अतः पाषाणरूपेण नाम शिलारूपेण तत्र कठोरता जायते। अतः सः तत्तद्दधि अथवा तद्घृतं तज्जलं तत्सर्वमपि तत्र शिलेयम् इति भवितुम् अर्हति। शिला इव इति उच्यते इति कृत्वा, एवं किल। ततः अग्रे कथयति, व्याख्याता कथयति योगेति। तन्नाम तत्र मूले उक्तं खलु, योगविभागाद्धञपीत्येके इति। नाम प्रकृते अस्य सूत्रस्य योगविभागः कर्तव्यः। सूत्रद्वयम् अत्र कर्तव्यम्। एकं सूत्रं शिलायाः इति, द्वितीयं च सूत्रं ढः इत्येवं रूपेण। कुतः इदम् उच्यमानं वर्तते, तत्र प्रयोजनं किम् अस्ति, ऋषेः तत्र का दृष्टिर्वर्तते इति तत्र अधुना वक्ष्यते। तत्र मूलं यदि वयं पश्यामः, तत्र उच्यते योगविभागाद्धञपीत्येके, नाम पक्षे प्रकृते ढञपि भवतु, तर्हि सूत्रद्वयं भविष्यति। शिलायाः इत्येकं सूत्रं, ढः इति च अपरं सूत्रं भविष्यति। तर्हि प्रथमं यत् सूत्रं तत्र वर्तते शिलायाः इति, तत्र गतसूत्रात् ढयः अपि अनुवर्तनं भविष्यति। ढञ् ढे च प्रत्यये तत्र अयमेव विशेषः वर्तते। एकः अनुबन्धयुक्तः वर्तते, अपरः अनुबन्धरहितः वर्तते। अनुबन्धयुक्तता यत्र वर्तते तत्र तु ञत्वात् आदिवृद्धिः भविष्यति इति अस्ति विशेषः। अतः आदिवृद्धौ सत्यां तत्र इ वर्णः यः वर्तते तस्य ऐ इति वर्णत्वेन श्रवणं भविष्यति, एवं खलु। शैलेयः, शैलेयम् इत्यपि पक्षे प्रयोगः अत्र उपलब्धः भविष्यति। सम्यक्। तदेव कथयति ढञ् इत्यनुवर्तते इवे इति च, नाम योगविभागात् अनन्तरं यत् सूत्रं लब्धं तत्र अनयोः द्वयोः पदयोः अनुवृत्त्या रूपद्वयं लभ्यते इति भावः। शैलेयम् इत्यपि सिद्ध्यति, उक्तमेव ञत्वात् आदिवृद्धिः स्त्रियाङि च फलम् इति अस्ति। नाम स्त्रियां तर्हि शैलेयी इत्यपि प्रयोगः भविष्यति, एवं खलु। अग्रे कथयति ढः इति द्वितीयो योगः, नाम द्वितीयं सूत्रं ढः इति लभ्यते। कथयति शिलायाः इत्यनुवर्तते, तत्र शिलायाः इत्यस्य अनुवर्तनं भविष्यति। उक्तः अर्थः नाम तस्य यः अर्थः
लप्स्यते स तु अर्थः अस्माभिः उक्तः एव इति भावः। समीचीनम्। ततः अस्मिन् सूत्रे एतावानेव विशेषः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं वर्तते एवं शाखादिभ्यो यः इति। सूत्रे द्वे पदे स्तः शाखादिभ्यः इति एकं, यः इति च अपरं। सम्यक्। शाखा आदिः येषां ते शाखादयः तेभ्यः शाखादिभ्यः। यः यः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। वा न वा? इवे प्रतिकृतौ इत्यस्मात् इवे इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येते च अधिकाराः अत्र उपलभ्यन्ते, सम्बध्यन्ते। अग्रे कथयति यत् इति तु अपपाठः। नाम शाखादिभ्यो यत्, एषः तु अपपाठः वर्तते। किमर्थम् अपपाठः वर्तते तत् अग्रे कारणं दर्शयिष्यति। ततः पूर्वं वयम् अत्र शाखादिगणे ये शब्दाः पठिताः वर्तन्ते तान् शब्दान् सकृतगणपाठे पठामः। शाखा, मुख, जघन, शृङ्ग, मेघ, अभ्र, चरण, स्कन्ध, स्कन्द, उरुस्, शिरस्, अग्र, शरण। सम्यक्। इति इमानि पदानि अस्मिन् अथवा एते शब्दाः अस्मिन् शाखादिगणे भवन्ति। ततः सूत्रार्थः तु ज्ञातः एव। नाम इवार्थे शाखादिगणपठिताः ये सन्ति शब्दाः तेभ्यः य इति प्रत्ययः भवति। इदानीम् आगच्छन्तु व्याख्यानं प्रति। कथयति यत् इति त्वपपाठः। नाम अत्र यत् इत्येवमपि कश्चन पाठः दृश्यते। सः पाठः तु न युज्यते, दुष्टः सः पाठः। शाखादिभ्यो यः इत्येव पाठः कर्तव्यः। कुतः कथयति तैत्तिरीये मुख्यो भवति इत्यादौ। नाम तैत्तिरीये वेदे मुख्यो भवति इति प्रयोगः उक्तः। इत्यादौ मुख्यशब्दस्य आद्युदात्तत्वदर्शनात्। मुख्यशब्दः यः वर्तते तस्य आद्युदात्तत्वेन दर्शनं तत्र भवति। नाम तत्र आद्युदात्तस्वरः दृश्यते। कथयति उगवादिसूत्रभाष्ये विरुद्धत्वाच्च। यदि यत् प्रत्ययः क्रियते तर्हि तस्य तित् कारणात् तित् स्वरः अत्र प्रवृत्तः भविष्यति। तित् स्वरः यदि प्रवृत्तः तर्हि आद्युदात्तत्वं न भविष्यति, यश्च तैत्तिरीये दृश्यते। किञ्च उगवादिभ्यो यत् इति सूत्रे भाष्ये तत्र इत्थं ज्ञायते यत् प्रकृते शाखादिभ्यः यः, नाम य इत्येव प्रत्ययः वर्तते। यत् नास्ति तत्र सानुबन्धकत्वम् अस्य नास्ति, निरनुबन्धकत्वम् एव अस्य अस्ति इति तत्रत्य भाष्य प्रामाण्येन इत्थं ज्ञायते। अन्यथा भाष्यविरोधः स्यात्। अतः य इत्येव प्रत्ययः तत्र कर्तव्यः। तत्र उदाह्रियते शाखा इव शाख्यः, मुखम् इव मुख्यः, जघनम् इव जघन्यः। एवं खलु? अभ्रम् इव अभ्र्यः, अभ्र्यः इत्येव अस्ति खलु अग्रे। ततश्च शरणम् इव शरण्यः इति। अग्रे सूत्रमस्ति द्रव्यञ्च भव्ये इति। सूत्रे त्रीणि पदानि वर्तन्ते। द्रव्यम् इति च इति अव्ययं, भव्ये इति च सप्तम्यन्तं वर्तते।
परन्तु गतसूत्रस्य उदाहरणानाम् अर्थविषये अस्माभिः चिन्तनं किञ्चित् कर्तव्यम् अस्ति। अतः तत् किञ्चित् अर्थविषये दृष्ट्वा पुनः अग्रे गच्छामः। शाखा इव शाख्या इति उक्तं खलु, जघनम् इव जघन्यः इत्युच्यते। सम्यक्, जघनं नाम तदेव जानुतः आरभ्य बस्त्यन्तः भागः, मांसाधिक्ययुक्तः भागः शरीरे यः भवति तस्य जघनम् इत्युच्यते किल। अतः तद्वत् यद्भवति तत् जघन्यम् इत्युच्यते। तत्र नाम घृणितकार्ये अयं शब्दः रूढः भवति, अथवा जघनम् इव यद्वर्तते अथवा तद्वद् यद्दृश्यते तद्वदपि कदाचित् अर्थः स्वीकर्तुं शक्येत। प्रयोगः एव अत्र प्रमाणम्। अग्र्यः, अग्रः इव अग्र्यः इति भवति यप्रत्ययः सर्वत्रापि वर्तते। नाम अग्रभागसदृशः सः अग्र्यः। एवमेव शरण्यः, शरणम् इव शरण्यः इत्यपि भवति। समीचीनं। ततः इति अर्थविषये किञ्चित् उक्तम्। अधुना अग्रिमं सूत्रं पश्यामः। द्रव्यञ्च भव्ये, द्रव्यम् इति प्रथमान्तं, च इति अव्ययं, भव्ये इति सप्तम्यन्तं पदं भवति। समीचीनम्। अत्र इवे प्रतिकृतौ इत्यस्मात् इवे इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र लभ्यन्ते। शाखादिभ्यो यः इत्यस्मात् सूत्रात् यः इत्यपि अनुवर्तते। अग्रे कथयति, दृशब्दात्, नाम सूत्रस्य अर्थः अस्ति उच्यमानः। दृशब्दात् इवार्थवृत्तेः, नाम उपमानार्थवृत्तेः, नाम उपमानार्थे नैव इवार्थवृत्तिः कः? दृशब्दः। दृशब्दः इवार्थवृत्तौ यदा विवक्षितः भवति तर्हि तादृश अर्थापन्ने अर्थापन्नात् दृशब्दात् यप्रत्ययः निपात्यते। य इति यः प्रत्ययः वर्तते तस्य निपातनं क्रियते। भव्ये उपमेये गम्ये इति। एवं खलु। नाम भव्यत्वं तत्र गम्यमानं स्यात्। उपमेयं यद्वर्तते तस्य भव्यत्वं गम्यमानं स्यात्। नाम उपमेयः अत्र भव्यः स्यात्। भव्यशब्दस्य अर्थं कथयति, भव्यः आत्मवान्, आत्मवत्वम् अर्थात् इतोपि तत्र अर्थविस्तारः यदि ज्ञेयः तर्हि भव्यः नाम तदेव भव्यत्वं नाम पात्रता इति। भव्यः नाम पात्रम् इति भावः। तन्तु दयायाः पात्रं नास्ति इति खलु वदामः। अतः पात्रम् इत्यपि अर्थम् अत्र भव्यशब्दस्य गृहीतुं शक्नुमः। विशिष्टः अत्र अर्थः वर्तते। कथयति, अभिप्रेतानाम् अर्थानां पात्रभूतः इति वा तत्र उच्यते। अभिप्रेतानाम् अर्थानां यः पात्रभूतः भवति सः अत्र भव्यः इत्युच्यते। तर्हि निपातितशब्दः कः? द्रव्यम्। उदाहरणं तत्र दत्तं, द्रव्यम् अयं ब्राह्मणः, नाम अयं ब्राह्मणः पात्रतासम्पन्नः उत्तमः वर्तते इति। कथयति, द्रुहवृक्षः सः यथा पुष्पफलादिभाक्, पश्यन्तु कथम् अत्र नाम उपमानत्वं गम्यते तद् बोधयन् अस्ति। द्रुः अर्थात् वृक्षः, सः वृक्षः यथा पुष्पफलादिभाग् भवति एवम् अभिमतफलपात्रभूतः इत्यर्थः। एवं खलु।
नाम पात्रत्वं यस्मिन् वर्तते। अत्र सामान्यनपुंसकत्वेन नपुंसकत्वं द्रव्यमिति शब्दे व्यवह्रियते। यथा दयायाः पात्रम् अस्ति अयं ब्राह्मणः, तद्वत् अत्र द्रव्यशब्दस्य नपुंसकलिङ्गत्वात् अत्र नपुंसकलिङ्गत्वेन एव प्रयोगः भवति। स्पष्टतार्थम् अत एव तत्र उक्तम् एवम् अभिमतफलपात्रभूतः इत्युक्तम्। अन्यथा अत्र धेतुः एषा विचिकित्सा अथवा जिज्ञासा भवति। द्रव्यमिति नपुंसकलिङ्गे, ब्राह्मणः इति पुल्लिङ्गे इति कथम्? कथयति यद्वा द्रुः कल्पवृक्षः अत्र विवक्षितः स इव अभिमतार्थभागित्यर्थः। द्रु इत्यनेन कल्पवृक्षस्यापि अत्र विवक्षा क्रियते। तद्वत् पात्रत्वं यस्मिन् वर्तते अथवा पात्रं यः वर्तते सः अयं ब्राह्मणः। कथयति यप्रत्यये ओर्गुणः अवादेशः। द्रु इत्यस्मात् यप्रत्ययो भवति, द्रु इत्यस्य यः उकारः वर्तते तस्य स्थाने ओकारः आगच्छति, तदनन्तरं तस्य अवादेशः भवति। द्रव्य द्रव्य इति सिद्ध्यति। ततः अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रे सूत्रं वर्तते कुशाग्राच्छः इति। सूत्रे द्वे पदे स्तः। कुशाग्रात् इत्येकं, छः इति च अपरं। कुशाग्रात् इति पञ्चम्यन्तं भवति, छः इति च प्रथमान्तं भवति। इवे इत्येव इति कथयति। अर्थात् इवे प्रतिकृतौ इत्यस्मात् इवे इति अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकः तद्धिताः, एते सर्वेपि अधिकाराः लभ्यन्ते। महाविभाषा अपि अनुवर्तते। अर्थात् वा, समर्थानां प्रथमाद् वा इत्यत्र यद्वर्तते वा इति। ततः कुशाग्रमिवेति मूले पश्यामः। कुशाग्रमिव कुशाग्रीया बुद्धिः। सादृश्यं कथं? सूक्ष्मत्वेन सादृश्यं वर्तते। नाम कुशाग्रवत् सूक्ष्म इत्यर्थः। कुशायाः अग्रभागः यथा सूक्ष्मः भवति, तद्वत् अस्य अपि अतीव सूक्ष्मा बुद्धिः वर्तते। सूक्ष्मतया चिन्तनम् एषः करोति, अतः एषः कुशाग्रः वर्तते। अतः अस्य बुद्धिः कुशाग्रीया बुद्धिः वर्तते। एवं खलु इति अयं विषयः, अयं विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते समासाच्च, नैव समासाच्च तद्विषयात् इत्यस्ति। सूत्रस्य पदच्छेदः, पदपरिचयः प्राप्तव्यः। समासात् इति पञ्चम्यन्तं पदं भवति, च इति अव्ययपदं भवति, तद्विषयात्, तद्विषयात् इति पञ्चम्यन्तं पदं भवति। समीचीनं। प्रकृते तस्य विषयः, तद्विषयः, तस्मात् तद्विषयात्। तस्य इत्यनेन किं ग्राह्यम् इत्यस्मिन् विषये यद्यपि अग्रेपि चर्चा करिष्यते, परन्तु तस्य अर्थात् इवार्थस्य इति अत्र बुद्धौ स्थापनीयम्। प्रकृते कुशाग्राच्छः इत्यस्मात् सूत्रात् छः इत्यनुवर्तते। इवे प्रतिकृतौ इत्यस्मात् इवे इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः इत्येते च अधिकाराः अत्र लभ्यन्ते। समीचीनम्। ततः सूत्रार्थः करिष्यते, परन्तु ततः पूर्वं काश्चन स्पष्टताः व्याख्यात्र उच्यमानाः वर्तन्ते, क्रियमाणाः वर्तन्ते। यद्यपि इवार्थसम्बन्धः यः समासः भवति, तस्मिन् समासे
यत् प्रातिपदिकं लब्धं भवति तस्मात् च प्रत्ययः भवति इति अग्रे पठिष्यते अस्माभिः। अस्तु, व्याख्याता कथयति तच्छब्देन प्रकृतः इवार्थः परामृश्यते इति। तद्विषयात् समासाच्च तद्विषयात् तस्य विषयः नाम कस्य विषयः? इवार्थस्य विषयः। इवार्थश्च अस्माभिः इवे प्रतिकृतौ इत्यतः आरभ्य पठ्यमानः एव वर्तते। अतः इवार्थं वयं सम्यक्तया जानीमः इति कथयति। तदाह इवार्थविषयात् मूले पश्यन्तु। इवार्थविषयात् समासात् छः स्यात्, सरलः सूत्रार्थः, परन्तु उदाहरणे अग्रे सन्ति विशेषाः। अत्र समासे इवार्थ नाम समासप्रातिपदिकं यद् वर्तते, समासस्थं यत् प्रातिपदिकं वर्तते, तस्मात् तत्र नाम तत्र इवार्थः कथं भवति? यदुदाहरणम् अस्माभिः स्वीकर्तव्यं वर्तते तस्मिन् उदाहरणे इवार्थः कथं गम्यते तद् अस्माभिः अत्र सम्यक्तया अवगन्तव्यं वर्तते। तादृशात् समासात् सुप्रत्ययः भविष्यति तावदेव। कथयति व्याख्याता इवार्थः सादृश्यम् कथयति इवार्थः सादृश्यम् उपमानोपमेयभावात्मकम् इति। इवार्थः अर्थात् सादृश्यं भवति। सादृश्यं चेत् तत्र उपमानस्य अपेक्षा भवति, उपमेयस्यापि अपेक्षा भवति, तदा एव सादृश्यं प्रकटयितुं शक्यते। अन्यथा सादृश्यधर्मः अपूर्णः अथवा सादृश्यम् अत्र वर्तते इति वक्तुं न शक्नुमः। अनयोः द्वयोः उपस्थित्यैव सादृश्यस्य कथनं सम्भवति नान्यथा। सम्यक्। तद्विषयकात् नाम तद्विषयकात् समासात् इत्यर्थः। कथयति सादृश्यवत् अर्थबोधकात् समासात् इति यावत् नाम सादृश्यवत् अर्थस्य बोधः यस्मात् समासात् यस्मात् समस्तपदात् जायते तादृशसमासात् च प्रत्ययः भवति। स्वार्थिकः एव अयं, परन्तु तस्मिन् समस्तपदे इवार्थः स्यात् इति भावः। समीचीनम्। अग्रे कथयति यद्यपि घनश्यामः इति समासोऽपि घनश्यामः इति यः समासः वर्तते सोऽपि सादृश्यवदर्थबोधकः सादृश्यवत् अर्थस्य बोधनं कारयति। तथापि नाम अस्माभिः घन इव श्यामः घनश्यामः इति पठितं खलु, तत्रापि सादृश्य अर्थबोधः भवति। तथापि कथयति सादृश्यवत् अर्थबोधकसमस्यमान यावत् पदावयवकात् समासादिति विवक्षितमिति न दोषः। नाम तादृशं पदमपेक्षितं समासे यस्मात् समस्तात् समग्रादपि पदात् सादृश्यार्थः अवगम्यमानः स्यात्। घनश्यामः इत्यत्र तु वयं घन इव श्यामः तत्पुरुषसमासः भवति, कश्चन तत्र जनः भवति, सः घनश्यामः भवति। एवं खलु। अत्र किमुच्यते सादृश्यवत् अर्थबोधकसमस्यमान यावत् पदावयवकत्वात् नाम सादृश्यवत् अर्थबोधकत्वं स्यात् कस्य समस्यमान यावत् पदावयवकस्य समासस्य। अर्थात् तत्र यावन्ति पदानि समस्यमानानि सन्ति, पूर्वपदं वा उत्तरपदं वा ततोपि अधिकानि पदानि वा सन्ति, तैः पदैः तत्र सादृश्यस्य एव अर्थः अवगम्यमानः स्यात्। एवं खलु। नाम तत्र सादृश्यस्य विरमणं न स्यात्।
घन इव श्यामः इति उक्ते सति तु तस्य कस्मिंश्चित् भागे नाम घन इव श्यामः वर्तते यः सः घनश्यामः एषः घनश्यामः इत्युच्यते। नाम कश्चन भेदः तत्र वर्तते। नाम तत्र यावन्ति अपि पदानि सन्ति तावद्भिः सर्वैः अपि पदैः सादृश्यस्य एव ग्रहणं क्रियते इति नास्ति, ग्रहणं भवति इति नास्ति। यतः तत्र उपमानं सामान्यवचनेन सह समस्यते। तत्र उपमानोपमेययोः उभयोः अपि सादृश्यकथनाय समासे सन्निवेशः अथवा समासे अन्तर्भावः न भवति, एवं खलु। परन्तु उपमानस्य उपमेयेन सह उपमानस्य सामान्यवचनेन सह समासः भवति, एवं खलु। अतः उभाभ्यामपि पदाभ्यां तत्र अथवा उभाभ्याम् एव पदाभ्यां तत्र सादृश्यं बोध्यते इति तु नास्ति खलु। सादृश्यं तु यः वर्तते घनश्यामः कश्चन पुरुषः तस्य अपि च घनः यः वर्तते तस्य, तयोः मध्ये सादृश्यं तत्र भवति। मध्ये सामान्यवचनत्वेन नाम उभयत्र समानधर्मः यः वर्तते श्यामत्वं तद्वाचकं सामान्यपदत्वं यद् भवति तेन सह समासः भवति। अत्र तथा नास्ति। अत्र तु यावन्ति अपि पदानि समस्यमानानि सन्ति समासे तैः सर्वैः अपि पदैः सादृश्यम् अवगम्यमानं स्यात्। तदेव उक्तं सादृश्यवदर्थबोधकसमस्यमान यावत् पदावयवकात्, नाम यावन्ति अपि पदानि तत्र वर्तन्ते तादृशसमासात् अयं छ प्रत्ययः भवति इति न दोषः। अतः घनश्याम इत्यादि पदात् छ प्रत्ययः न भवति। यतोहि तत्र सादृश्यवदर्थबोधकसमस्यमान यावत् पदावयवकत्वस्य अभावः भवति। अतः गच्छता क्रमेण स्वयं तत्र उदाहरणस्य अधिकस्पष्टतयापि विषयः स्फुटतां च यास्यति। परन्तु सद्यः श्रोतव्यम्। अत्र यद् उदाहरणं दास्यते तद् उदाहरणं विचिन्त्य भवन्तः इतोपि यदि विचारं करिष्यन्ति, आम् किमर्थं तत्र घनश्याम इत्यत्र छ प्रत्ययः भवितुं नार्हति, किमर्थम् अत्र यद् उदाहरणं दत्तं तत्रैव अयं छ प्रत्ययः भवितुम् अर्हति। अतः अत्रत्यम् उदाहरणम् अवगत्य इतोपि तत्र कदाचित् अस्माकं स्पष्टता अधिका जायेत। समीचीनं कथयति छस्यादिति नाम चकारेण पूर्वसूत्रोपात्तच्छस्य अनुकर्षणादिति भावः। नाम प्राक्तनसूत्रं यद् वर्तते तस्मात् छ इति अत्र उपादीयते। अतः ततः तस्मात् इति। अग्रे कथयति इवार्थे इति शेषः। इवार्थे भवति तत्तु सूत्रार्थः अस्माभिः दृष्टः एव। इवार्थविषयात् समासात् कथयति पूङाञ्ञः इत्यतः प्रागिवाधिकारः। अग्रे एकं सूत्रं पठिष्यते पूङाञ्ञो ग्रामणी पूर्वात् इत्यतः पूर्वम् इवे प्रतिकृतौ इत्यस्मात् यः इव इति आगच्छति ततः पूर्वम् इवाधिकारो भवति। तेन किं कथयति ततश्च इवार्थकसमस्यमान यावत् पदकात् समासाद् इवार्थे छः स्यात् इति लभ्यते। अतः अत्र अयम् अर्थः लभ्यते आहत्य किम् समस्यमान यावत् पदकात् समासात्। इवार्थे एव तत्र समस्यमानानि पदानि स्युः। सर्वाणि अपि पदानि तत्र इवार्थे एव समस्यमानानि तत्र यानि समस्यन्ते यानि पदानि तानि सर्वाणि अपि इवार्थे विद्यमानानि स्युः। तादृशसमासात् छ प्रत्ययः भवति इति भावः। यदि अयं विधिः पूङाञ्ञो इति सूत्रात् अनन्तरम् अथवा इति सूत्रात् ऊर्ध्वं यदि अभविष्यत्
तर्हि इवार्थः अत्र न लभ्यते स्म, परन्तु स्मारितवान् ग्रन्थकारः यत् तावत्पर्यन्तम् इवार्थः अस्ति, अतः अत्र इवार्थः अस्मिन् सूत्रेपि सम्बध्यते इति भावः। समीचीनम्। उदाह्रियते, व्याख्याता इङ्गितं करोति, काकतालीयः देवदत्तस्य वधः एतेन काकतालीयन्यायोपि अस्माकं स्पष्टः भविष्यति। अत्र रुचिकरम् इदम् उदाहरणम् अपि अस्माभिः अधीतं भविष्यति। एवं खलु, काकतालीयो देवदत्तस्य वधः इत्युच्यते किल। कथम् अत्र, नाम वस्तुतः समस्तपदं किं, काकताल इति समस्तपदम् अत्र वर्तते, परन्तु तत्र सादृश्यं किं, कीदृशं, तत्सर्वं पठनीयं वर्तते। तद्बोधयति व्याख्याता। काकः कश्चित् अकस्मात् तालवृक्षस्य मूलं गतः तालफलपतनान् मृतः। एवं खलु, तालवृक्षः भवति, तस्य अधः गतवान्, तस्य अधः उपविष्टवान् काकः। यत् क्षणे उपविष्टः तत्क्षणे एव उपरिष्टात् काकवृक्षस्य फलं तस्य उपरि पतितं, तत्रैव स्वाहा मृतः। यथा तस्य काकस्य तालवृक्षस्य अधः गत्वा मरणं जातं, तथैव कथयति अग्रे, तथैव कश्चित् देवदत्तः अकस्मात् निर्जनप्रदेशे क्वचित् गतः। एवं खलु, निर्जनप्रदेशं प्रति अयं देवदत्तः गतवान्, चोरेण हतः। गतः आसीत् वराकः, यथा गतः तत्क्षणे एव तत्र चोरः आदौ एव विद्यमानः आसीत्, तेन तस्य हननमेव कृतम्। समीचीनं। तत्रेदं वाक्यं प्रवृत्तं, तत्र इदं वाक्यं यद् वर्तते तस्य प्रवर्तनं जातम्। कथयति, अत्र समासार्थगतं सादृश्यम् एकम्। एवं खलु, प्रत्ययार्थगतम् अन्यत् सादृश्यञ्च भासते। एवं खलु, सादृश्यद्वयं प्रत्ययेन अपि अत्र एकं सादृश्यं उच्यते। समस्तपदं यद् वर्तते तत्रापि एकं सादृश्यं भासते। पश्यन्तु कथयति, तथा हि काकागमनम् इव तालपतनम् इव। काक आगमनम् इव तालपतनम् इव काकतालम् इति समासस्य विग्रहः भवति। नाम यथा काकस्य आगमनं तद्वत्, यथा तालस्य पतनम् अथवा तालफलस्य पतनं तद्वत् अस्य देवदत्तस्यापि आगमनं, देवदत्तस्यापि मरणं चोरसकाशात्। अतः काकगमनम् इव तालगमनम् इव। तर्हि पश्यन्तु, अत्र यावत् पदानि समस्यमानानि वर्तन्ते, अर्थात् यावन्ति अपि पदानि अत्र समस्यमानानि वर्तन्ते, वस्तुतः समासस्तु काक ताल अनयोः मध्ये एव भविष्यति। इमानि एतत् पदद्वयमपि सादृश्यवाचकं वर्तते। घन इव श्यामः इति तत्र एवं भवति वा, न भवति खलु। तत्र कथं कुर्मः, नाम तत्र घन इव श्यामः इत्येव खलु वदामः। घन इव श्याम इव इति तु न खलु कथयामः। तादृशं तु विग्रहम् एतावता न वयं श्रुतवन्तः, न दृष्टवन्तः, परन्तु अत्र श्रूयमाणं वर्तते। अतः विशेषः एषः। समीचीनं। किं कथयति, काकागमनम् इव तालपतनम् इव काकतालम् इति समासस्य विग्रहः भवति इति। एवं खलु। इतः अग्रे अत्र
अस्ति विशेषः ज्ञातव्यः इतोपि तं विशेषं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य अस्माकं क्रमे द्वितीयः एषः पाठः सम्पन्नतां गतः। अग्रिमे पाठे एतस्य एव विचारस्य अनुवर्तनं कुर्वन्तः अग्रे वयं गमिष्यामः। काकतालीयम् इति। नमः सर्वेभ्यः श्रोतृभ्यः।